శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతః శృण्वन्नोतिभिस्सेदसादनं प्रणो देवी सरस्वती वाचेभिर्वाजिनीवते दीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्. भ्रातरग्निं भ्रातरिन्द्रगुं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विनः भ्रातर्जितं भूषणं ब्रह्मणस्पतिं भ्रातः सोममतरुद्रगुं हुवेम भ्रातर्जितभगमुग्रगुं हुवेम वयं पुत्रमतिथेर्यो विधर्तात् आर्द्रश्चिद्ध्यं मन्यमानस्त्वरच्युत राजा सिद्ध्यं भगं भक्षेभ्यः भगप्रणेधर्भगः सत्यराजः भगेमान्दियमुदपदन्नः भगप्रणोचने गोभिरश्वैः भगप्रणवर्भवन्तस्यामः उतेदानीं भगवन्तस्यामः उदप्रविद्धोदमध्येन्नः उदोदिता भगवन् सूर्यश्च वयं देवानागुं सुमतौ श्यामः भग एव भगभागुमस्तु देवाः तेन वयं भगवन्तः स्यामः त्वं त्वा भगः सर्वहिद्यो हवीमे षणो भगपुरयेतावभेह समद्भरायोषसो नमन्थ दधिघ्रावे वशुचये पदाय अर्वाचीर्णं वसुभिधं वहन्नः रसमिवाश्वाभाजिनः वहन्तु अश्वावतेर्कौमतेर्नौषासः ीरवतेर्सतमुच्छन्तु भद्राः कृतं दुहानागं विश्वधप्रवीणाः यूयं पादस्वस्तिभिः सदा नः यो मा आग्नेर्भाग्यरगुं सन्तमता भागं सुकीर्षते अभागमग्ने तं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं वेद पुष्पवान् प्रजावाहान् पशुमान् भवते चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वाग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपदायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति
चंद्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सु नाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसय्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसो परेण नाकं निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् संन्यासयोगाध्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे दख्रं विभापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसगस्थं तत्रापि दग्धं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्त्वमहेश्वरः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु शान्ति शान्ति शान्तिः मातंगवदना नंद सधना
मातंगवदना महादेव शिव शंभो नंदन महादेव शिव शंभो नंदन आतंगवदन आनंद सदन आनंद सदन माय विनाशक मूषिकवाण माय विनाशक मूषिकवाण मात महेश्वरी भवानी नंदन मात महेश्वरी भवानी नंदन महागणपते मंगलचरण महागणपते मंगलचरण महागणपते मंगलचरण महागणपते मंगलचरण महागणपते मंगलचरण महागणपते महेश्वरी भवानी नंदन महागणपते मंगलचरण महागणपते मंगलचरण महागणपते मंगलचरण
लक्ष्मी सरस्वती साई भवानी दुर्गा लक्ष्मी सरस्वती साई भवानी जय मा जय मा जय मा साई लक्ष्मी सरस्वती साई भवानी मंगलकारिणी साई मंगलवासिनी सत्यस्वरूपिणी साई संकटहारिणी जय जय माता लक्ष्मी सरस्वती साई भवानी लक्ष्मी सरस्वती साई भवानी शंभो शंकरा शिव शंभो शंकरा शंभो शंकरा शिव शंभो शंकरा शंभो शंकर सांब सदा शिव शंभो शंकरा
नारायण हरि नारायण
साई दरबार में आओ आओ, साई दरबार में आओ आओ, कीर्तन करो बसाई के, संकीर्तन करो बसाई के, शयन तुम्हारे सुंदर आई हमारे प्राण सखा, शरण पढ़ूं मैं शरण तुम्हारे, शरण तुम्हारे, कीर्तन करूं बसाई के, कीर्तन करूं मैं साई के, साई दरबार में आओ आओ, दरबार में आओ, कीर्तन करूं मैं साई के, कीर्तन करूं मैं साई के, शरण तुम्हारे सुंदर सुंदर, आई हमारे प्राण सखा, शरण पढ़ूं मैं शरण तुम्हारे, कीर्तन करूं बसाई के, कीर्तन करूं बसाई के, साई दरबार में आओ आओ, ओम नमः शिवाय नमो नारायण, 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 नमो नारायण, शांति शांति शांति, समस्त सुखा सुखिनो भवन्तु, समस्त लोका सुखिनो भवन्तु, समस्त लोका
सुखिनो भवन्तु ॐ शान्ति शान्ति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।